कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्चिन्वन्नोतिवित्सीदसादनम्। ॐ श्रीमहागणपतये नमः। हरि ओम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य त्रिविधवक्त्राद्या पारिषद्या परश्शतम् विघ्नं निघ्नन्ति सततं विश्वस्येनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकदातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैष्णवाय उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणम् सुमन्तकं कवचं तत्प्राप्नुयुर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयं नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् सुवर्णमस्यं च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मो विगतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेत् नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिन् प्रलयं यान्ति पुनरेवैवक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपदे विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो नष्टस्तदा देवो भगवान् देवकीसुतः। अमृतां शुद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामाहृदयं तस्य शान्त्यन्ते विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोः दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः। श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां शुद्भवो भानुरिति बीजम् देवकी नन्दन सृष्टेति शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः। शङ्खभृङ्गण्डकी चक्रीति कीलकम् शान्तधन्वाकराजैत्यस्त्रम् रथाङ्गवाणि लक्ष्योभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ज्ञानम्। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः। ज्ञानम् श्रीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां
मालास्मितासनस्तस्फटिकमणिनिवैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरसितैर्मुक्तपीयूषवर्षैः आनन्दीन पुनीयाकरिणलितकथा शङ्खपाणिर्मुकुन्दः भूपादो यस्य नाभिर्व्यसुरनिलक्षत्रसूर्यौ च नेत्रे कर्णावासास्यौ मुखनमिदहनो यस्य वास्तेयभक्तिः अध्यक्षं यस्य विश्वं सुरनरकरतो गोपिगन्धर्वदैत्यैः चित्रं ब्रह्मं यदेकं त्रिभुवनमभुजं विश्वमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं वीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्यो वेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं शङ्खचक्रं सकलीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य एव सिंहासनोपरि आसीनमम्बुदश्यामं मायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ नमो भगवते वासुदेवाय ॐ विश्वस्मै नमः ॐ विश्वं विष्णुर्वचकारो भूतभव्यभवत्प्रभुः भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोत्तर एव च योगो योगविदान्येता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्तानुर्भूतादिर्विधिरव्ययः सम्भवो पावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयं भूषम्भुरादित्य पुष्कराक्षो महासनः अनादिजगमदातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो महत्प्रभुः विश्वकर्मा मनुस्रष्टा सविश्वस्रविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्ष प्रदत्तनः प्रभूतस्त्रिलोकाम पवित्रं मङ्गलं परम् ईशान प्राणव प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजापवः संवत्सरो ज्ञान प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्धः सिद्धिः सर्वाधिरच्युतः विशालविरमेयात्मा सर्वयोगविनुसृतः वसुर्वसुमनः सत्यः समात्मा संविदः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रो विश्वयोनिश्रुतिश्रवाः अमृतशाश्वतस्तारुपरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वसेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षो सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशः चतुर्भुजः राजिष्णो भोजनं भोक्ता सविष्णो जगदापितः अनको विजयो जेता विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः प्रांशो नमो सुधिरोचितः अतीन्द्रसङ्गरः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महामतिः अनिर्देशबहुः श्रीमान् अमेयात्मा महात्रिः महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतवा पद्मनाभः प्रजापतिः अमृतो सर्वऋसिंहः सन्दाता सन्धिमास्तिरः अजो दुर्मर्शनश्वासा विश्रुतात्मा सुरारिः गुरुतमो रामः सत्यः सत्यपराक्रमः निमिषो निमिषस्तकनीवाचस्पतिरुदारतिः
अग्रणीग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रवर्तनः सहस्रवत्सरो वह्निरनिनो धरणीधरः सुप्रसादं प्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जन्मं नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टशिष्टगच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिरः सिद्धिसाधनः विशाखी वृषभो विष्णुर्वृषभर्मा विशोधरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिबिविष्टः प्रकाशनः ओजस्तेजो दुदिरः प्रकाशात्मा प्रदापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो मानुषशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यपवन्नादः पवनः पावनो नलः कामः कामगृत्कान्तः कामः प्रभुः युगादिगृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रवितन्दजित् इष्टो विशिष्टशिशेष शिखण्डीनंशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रदितः प्राणः प्राणदो वासुवानुजः अपाग्निरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहस्पानो राजिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिगणेश्वरः अनुकूलः सदावर्त पद्मी पद्मनिरीक्षणः पद्मनाभो नविन्दाक्ष पद्मगर्भः शरीरभृत् महन्तिरुद्धो वृत्तात्मा महाक्षो गरुडध्वजः अधुनश्रवो वीण समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः ईश्वरो रोहितो मार्गो हेतुर्दामोदरः स्वः महीधरो महाभागो वेदवानविदाशनः उद्भवक्षोभनो देव श्रीगर्भः परमेश्वरः हरणं कारणं कर्ता विकर्ता दहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः हरति परमस्पष्टः तुष्टः पुष्टसुवेक्षणः रामो विरामो विरतो मार्गो नेयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवप्रदः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदंशजः मृदसुदर्शनकारः परमेशी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तारो प्रमाणं बीजमव्ययम् अर्थो नक्तो महाकोशो महाभोगो महाधनः हरिर्विन्नस्तविष्टोतो धर्मयूपो महामनः नक्षत्रदेवी नक्षत्री क्षमः श्यामः समीहनः यज्ञयज्ञो महेयश्च कृतश्चक्रं सदां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुहृदः सूक्ष्मः सुघोषः सुधरः सुधृत् मनोहरोचितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वमसो व्यापी नैकात्मा नैककर्मणः वत्सरो वत्सलो वत्सी लग्नगर्भोदनेश्वरः धर्मकृद्धर्मी सदसक्षरमक्षरम् सहस्रांशुर्विदाता कृतलक्षणः गवस्देवी सत्त्वस्य सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतमृद्गोप्ता कवीन्द्रो भूरिदक्षिणः सोमको मृतमः सोम पुरुषित्पुरुषोत्तमः विनयो जय सत्यसन्तो दासाहस्रात्मदाम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बोरिजनन्तात्मा ममोदिशयोऽन्तकः अदो महास्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षिकविलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्कृतसाध्यक्षो महाश्रीरक्तकाञ्जलिः महावराहो गोविन्द सुषेण कनकाञ्जलिः गुह्यो कवीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गो दृढकृष्णो दृढसङ्कर्षणोच्युतः वर्णो वारुणो वृक्ष पुष्कराक्षो महामनाः
मनवान् बलवानन्दी वनमाली हरायुधः आदित्यो ज्योतिरादित्य सविष्णुर्गति सत्तमः सुधन्वाखण्डपरशुर्धारुणो द्रविणप्रदः दिवस्पृः सर्वविद्यासो वाचस्पतिरयो निरः गृहामासामशस्साम निर्वाणं वेषजं विषयन् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् सुभाङ्गः शान्तिदस्रष्टा कुमुदकुमलेशयः गोविदो गोपते गोप्ता वृषभाक्षो वृषप्रियः मणिवर्ती निवृत्तात्मा संश्रेष्ठा श्रीमगशिवः श्रीवत्सवक्षा श्रीवास श्रीवति श्रीमदाम्बरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीधर श्रेय श्रीमान् लोकत्रयाश्रयः स्वच्छ स्वङ्ग सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजयात्मा विधेयात्मा सकीर्तिश्चिह्न संशयः उदीर्णः सर्वदशश्रूरणीशः शाश्वतस्थिरः भूषयो भूषणो भूजिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः मणिरुद्रो प्रतिरथः प्रद्युम्नो विदविक्रमः कालनेमिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशकेशिरामणिः कामदेवः कामपालः कामी कान्तकृतागमः हरिकेशवविष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मविद्ब्रह्मा ब्रह्म ब्रह्मविवर्तनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोरगः महाकृतर्महायज्ञ महायज्ञो महाहविः सर्वप्रियस्तोत्रं सुधिस्तोतारणप्रियः पूर्णपूरयिता पुण्य पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेदा वसुप्रदः वसुप्रदो वसुदेवो वसुर्वसुमनाहविः सत्कृति सत्कृति सत्ता सद्बुद्धिः सत्परायणः शूरसेनो यजुश्रेष्ठः सन्निवासस्यामनः भूतावासो वासुदेवः सर्वासु निलयो नरः दर्पदो दृप्तो दुर्धरोधापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकः सवक्षन् किं यत्तः पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गः चन्दनाङ्गदी वीरः विषमशून्यो धृताशीरचलच्चलः अमानीमानयो मान्यो लोकस्वामी त्रिलोककृत् सुमेधा मेघजोधन्य सत्यमेधाधराधरः तेजो वृषोदिधरः सर्वशस्त्रप्रदाम्बरः प्रग्रहो निग्रहो व्यग्रो नैकस्मिन् गोकदात्मजः चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्बाहुः चतुर्वेदविवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरधिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतं दुःसन्तु वर्धनः इंद्रकर्मा कृतागमः उद्भवः सुन्दरः सन्दो रत्ननाभः सुलोचनः अर्घो वाचसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाकृतो महाकर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दः पर्जन्यः पावनो निलः अमृतांशो अमृतोः सर्वज्ञः सर्वतोमुखः सुरः सुरतः सिद्धः शत्रुदिः शत्रुदापनः न क्रोधो दुम्बरो शस्त्रः चाणूरान्त्रनिषूदनः सहस्राक्षी सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरणघोषिन्यो भयकृद्भयनाशनः अणुबृहत्कृतस्थूलो गुणवृन्दिर्गुणो महान् स्वास्थ्यं राघवंशो वंशवर्धनः भारवृत्तयुतो योगी योगीशः सर्वकामदः आश्रमश्रमणः श्यामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमैदानमः अपराजितः सर्वसहोनियं दानियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियारोढ प्रियप्रीतिवर्धनः ज्योतिर्सुरुचिर्बुधमुद्विमो रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो बुधमुद्भोक्ता सुकृतो नैकृतो प्रजः
अनिर्विघ्नः सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलव्ययः स्वस्ति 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 दक्षिणः अरौद्रं कुण्डली चक्री विक्रम योजितशासनः शब्दादिनः शब्दसः शिशिरः सर्वरीकरः अग्रोरग्रेशलो दक्षो दक्षिणवृष्णविनाम्बरः विद्वत्तमो वीरवयः पुण्यश्रवणकीर्तनः उद्धारणो दुष्कृतिः पुण्यो दुष्टप्रणाशनः वीरमारक्षणः सन्तो जीवनं पर्यवस्थितः अनन्तरूपो नन्दश्रीजितमन्युर्भयापहः चलश्लोकवेदात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरान्तरः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासः प्रजाकरः ऊर्ध्वसत्सदाचार प्राणद प्रणवप्रणः प्रमाणं प्राणनिलयं प्राणभृत् प्राणजीवनः तत्त्वं तद्विदेकात्मा जन्म मृत्युजरादिगः ऊर्ध्वस्वस्वस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभुक्यज्ञभुक्यज्ञी यज्ञभुक्यज्ञवाहनः यज्ञान्तकृत्यज्ञमुख्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शब्दवृन्नन्दकी चक्री शान्ततन्वानदातनः प्रदान्तवाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति वनमाली गति शाङ्की शङ्की चक्री चनन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गति शाङ्की शङ्की चक्री चनन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गति शाङ्की शङ्की चक्री चनन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवो विरक्षतु श्रीवासुदेवो विरक्षतु ॐ नमः इति कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् यैदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमद्वेषसमानवः वेदान्ततो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो सरसमुच्चस्य शूद्रस्य समवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् भक्तिमान्यः सदोस्ताय शुचिस्तत्समानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोति अनुत्तमम् भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवन्यरोगो धृतिमान् बलरूपगुणान्वितः रोगात्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् मुच्येत वीरस्य मुच्येतापन्नापदः दुर्गानिधिकरत्याशु पुरुषः पुरुषोत्तमम् सुवर्णाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् वासुदेव भक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं सममधीयान श्रद्धा भक्ति समन्वितः युक्तेनात्मा सुखशान्ति श्रीहृदि स्मृतिकीर्तिभिः न क्रोधो न समात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे यौषचन्द्राग्रनक्षत्रा संदिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसम् जगत्पदे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मनान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारप्रथमं परिकल्पते आचारप्रथमो धर्मो धर्मस्य प्रभुरच्युतः ऋषयपितरो देवा महाभूतानि दातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तदा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकश
त्रैलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वोऽव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेत् चेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रमोद्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् नरे यान्ति पराभवम् नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां भ्राता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयो ॐ नमः इति व्यास उवाच वासनात् वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति पार्वती उवाच येनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डिते नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नमः इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिवदारिणे नमः सहस्रकोटिवदारिणे ॐ नमः इति सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिं मम श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णा शुचिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रम् विमुक्तदुःखाः सुखिनो भवन्तु आर्ता विषण्णा शुचिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रम् विमुक्तदुःखाः सुखिनो भवन्तु आर्ता विषण्णा शुचिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रम् विमुक्तदुःखाः सुखिनो भवन्तु।